Jai Jai Sri Sudarshana. This is Sri Stuti, step 4. Shriman Venkatanathārya Kavitarkika Kesari Vedantacharya Varyo me Sannidhattam Sada Hridi Manatita Prathita Vibhavam Mangalam Mangalanam Vakshah Peethe Madhuvijayino Bhushayantim Swakantya Pratyakshanusravika Mahima Prarthininam Prajanam Shreyo Murtim Sriyamasharanastvam Sharanyam Prapadye Manatita Prathita Vibhavam Mangalam Mangalanam Vakshah Peethim Madhuvijayino Bhushayantim Swakantya Pratyakshanusravika Mahima Prarthininam Prajanam Shreyo Murtim Sriyamasharanastvam Sharanyam Prapadye Manatita Prathita Vibhavam Mangalam Mangalanam Vakshah Peethim Madhuvijayino Bhushayantim Swakantya Pratyakshanusravika Mahima Prarthininam Prajanam Shreyo Murtim Sriyamasharanastvam Sharanyam Prapadye Avirbhava Kalasha Jaladhavadhvare Vapi Yasyaha Sthanam Yasya Sarasi Javanam Vishnu Vakshasthalam Va Bhuma Yasya Bhuvanam Akhilam Devi Divyam Padam Va Stoka Prajnair Anavadhi Guna Stuyase Sa Katham Tvam Avirbhavah Kalasha Jaladhavadhvare Vapi Yasyaha Sthanam Yasya Sarasi Javanam Vishnu Vakshasthalam Va Bhoma Yasya Bhuvanam Akhilam Devi Divyam Padam Va Stoka Prajnair Anavadhi Guna Stuyase Sa Katham Tvam Avirbhavah Kalasha Jaladha Vadhvare Vapi Yasyaha Sthanam Yasya Sarasi Javanam Vishnu Vakshasthalam Va Bhoma Yasya Bhuvanam Akhilam Devi Divyam Padam Va Stoka Prajnair Anavadhi Guna Stuyase Sa Katham Tvam Stotau yatvam dishati bhavati dehibhistuyamana Tameva tvam anitaragati stotum asham samanaha Siddharambhah sakala bhuvanaslaghaniyo bhaveyam Sevapeksha tava charanayo shreyase kasya na syat Stotavyatvam dishati bhavati dehibhistuyamana Tameva tvam anitaragati stotum asham samanaha Siddharambhah sakala bhuvanashlaghaniyo bhaveyam Sevapeksha tava charanayo shreyase kasya na syat Stotavyatvam dishati bhavati dehibhistuyamana Tameva tvam anitaragati stotum asham samanaha Siddharambhah sakala bhuvanashlaghaniyo bhaveyam Sevapeksha tava charanayo shreyase kasya na syat Yat sankalpad bhavati kamale yatra dehinyamisham Janmasthema pralaya rachana jangama jangamanam Tatkalyanam kimapi yaminam ekalakshyam samadhau Purnam tejas phurati bhavati padalaksharasankam Yat sankalpad bhavati kamale yatra dehinyamisham Janmasthema pralaya rachana jangama jangamanam. तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। यत्सङ्कल्पाद्भवति कमले यत्र देहिन्यमीषाम्। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानाम्। तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समाधौ। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायम्। विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यम्। शेषश्चित्तं विमलमनसां मौलयश्च श्रुतीनां। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायम्। विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यम्। शेषश्चित्तं विमलमनसां मौलयश्च श्रुतीनां। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायम्। विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यम्। शेषश्चित्तं विमलमनसां मौलयश्च श्रुतीनां। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। उद्देश्यत्वं जननि भजतोरुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोर्येकशेषित्वयोगात्। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणः। नावच्छेदं भजति महिमा नर्तयन्मानसं नः। उद्देश्यत्वं जननि भजतोरुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणः। नावच्छेदं भजति महिमा नर्तयन्मानसं नः। उद्देश्यत्वं जननि भजतोरुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणः। नावच्छेदं भजति महिमा नर्तयन्मानसं नः। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धम्। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदम्। विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। ब्रह्मेशाद्या दधति युवयोरक्षसारप्रचारम्। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धम्। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदम्। विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। ब्रह्मेशाद्या दधति युवयोरक्षसारप्रचारम्। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धम्। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदम्। विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। ब्रह्मेशाद्या दधति युवयोरक्षसारप्रचारम्। अस्येषाना त्वमसि जगतः संश्रयन्ती मुकुन्दम्। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपनान्येवमावर्तयन्तः। नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। अस्येषाना त्वमसि जगतः संश्रयन्ती मुकुन्दम्। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवम् आवर्तयन्तः नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। अस्येषाना त्वमसि जगतः संश्रयन्ती मुकुन्दम्। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवम् आवर्तयन्तः नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथम्। किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः। त्वामेवाहुः कतिचित् अपरे त्वत्प्रियं लोकनाथम्। किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः। त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथम्। किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः आचख्युस्त्वां प्रियसहचरीं ऐकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। आपन्नार्ते प्रशमनविधौ बद्धदीक्षस्य विष्णोः आचख्युस्त्वां प्रियसहचरीम् ऐकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। आपन्नार्ते प्रशमनविधौ बद्धदीक्षस्य विष्णोः आचख्युस्त्वां प्रियसहचरीम् ऐकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दोरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। धत्ते शोभां हरिमरतके तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरणता तप्तजाम्बूनदाभा यस्यां गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेहोल्लसितलहरी विभ्रमं व्यक्तयस्ते। धत्ते शोभां हरिमरतके तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरणता तप्तजाम्बूनदाभा यस्यां गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते। धत्ते शोभां हरिमरतके तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरणता तप्तजाम्बूनदाभा यस्यां गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते। आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा। यस्यां नित्यं नयनशतकैर्येकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः। आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रोभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा। यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसो भावलेशैस्त्वदीयैः। आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा। यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसो भावलेशैस्त्वदीयैः। अग्रे भर्तुः सरसिजमये भद्रपीठे निषन्नाम् अम्भोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वाम् पुष्पासारस्थहितभुवनैः पुष्कलावर्तकाद्यैः क्लिप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः। अग्रे भर्तुः सरसिजमये भद्रपीठे निषन्नाम् अम्भोराशेरधिगतसुधा सम्प्लवाद् उत्थितां त्वाम् पुष्पासारस्थगितभुवनैः पुष्कला वर्तकाद्यैः क्लृप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः। अग्रे भर्तुः सरसिजमये भद्रपीठे निषन्नाम् अम्भोराशेरधिगतसुधा सम्प्लवाद् उत्थितां त्वाम् पुष्पासारस्थगितभुवनैः पुष्कला वर्तकाद्यैः क्लृप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः। आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थाम् शापाक्रान्ताः शरणमहमन्सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति। आलोक्य त्वाम् अमृतसहजे विष्णुवक्षस्थलस्थाम् शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति। आलोक्य त्वाम् अमृतसहजे विष्णुवक्षस्थलस्थाम् शापाक्रान्ताः शरणमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति। आर्तत्राणव्रतिभिरमृतासारनीलाम्बुवाहैः अम्भोजानाम् उषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यां तस्याम् अहमहमिकां तन्वते सम्पदोघाः। आर्तत्राणव्रतिभिरमृतासारनीलाम्बुवाहैः अम्भोजानामुषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यां तस्याम् अहमहमिकां तन्वते सम्पदोघाः। आर्तत्राणव्रतिभिरमृतासारनीलाम्बुवाहैः अम्भोजानामुषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यां तस्याम् अहम् अहमिकां तन्वते सम्पदोघाः। योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तम् धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायाम् तेषां भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनाम्। योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तम् धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायाम् तेषां भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनाम्। योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तम् धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायाम् तेषां भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनाम्। श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विनः सञ्चरन्ति। श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चोडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विनः सञ्चरन्ति। श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चोडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विनः सञ्चरन्ति। ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते। ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयां ते। ओरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामवेद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयां ते। जाताकाङ्क्षा जननि युवयोर्येकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुम्। जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुम्। जाताकाङ्क्षा जननी वयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्त्रिणाय प्रेत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते। वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुम्। सेवे देवि त्रिदशमहिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मम्। यस्मिन्नेशन्नमितशिरसो यापयित्वा शरीरम् वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः। सेवे देवि त्रिदशमहिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मम्। यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः। सेवे देवि त्रिदशमहिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मम्। यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः। सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रियेता कटाक्षैः। सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनगैरार्द्रियेथाः कटाक्षैः। सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैरार्द्रियेथाः कटाक्षैः। सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः। याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान्। सम्पद्यन्ते भवभयतमी भाणवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः। याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान्। सम्पद्यन्ते भवभयतमी भाणवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः। याचे किं त्वाम् अहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान्। माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननी युवयोर्येकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वम् किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि। माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननी युवयोरेकलक्ष्यं दयायाः। दत्तो युष्मत्परिजनतया देशिकैरभ्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि। माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः। दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि। कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः। कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः। कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः। उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति। उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति। उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रम् एतत् पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वादिद्विपशिरोभङ्गपञ्चानन पराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि। श्रीमते निगमान्तमहादेशिकाय नमः।